हरि ओम्। सर्वेभ्यः नमस्कारः। मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुर्गाणि परासुभार्यः भद्रं तन्नः यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सर्ष्ये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः। अस्माभिः गते पाठे यत् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरसिंहविरचितस्य अमरकोशस्य अध्ययनं कुर्वन्तः स्मः। अत्रापि प्रथमकाण्डस्य तत्र प्रथमवर्गस्य अस्माकं क्रमे 20 पाठः गतपाठः प्रवृत्तः। अस्मिन् 20तमे पाठे तत्र तावत् 39 यानि विष्णोः नामानि उक्तानि तेषु कानिचन नामानि देवकीनन्दनः शौरिः श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिर्धोक्षजः इति एतेन पद्येन दृष्टानि। ततः आ, एषः 20 पाठः, एकविंशश्च श्लोकः प्रवृत्तः। अधुना प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं क्रमे 21 पाठः आरब्धः भवति। तत्र च 22 श्लोकस्य श्लोकार्धम् अधुना वयं पठामः, अथवा अर्धं श्लोकं पठामः। तेन विष्णोः ऊनविंशतेः नाम्नाम् अत्र चर्चा सम्पन्ना भविष्यति। आ तर्हि पश्यन्तु, अर्धश्लोकम् इत्थं पश्यामः। विश्वम्भरः कैटभजित् विधुः श्रीवत्स लाञ्छन एवमस्ति। अत्र एकं नाम अस्ति विश्वम्भरः, द्वितीयं नाम अस्ति कैटभजित्, तृतीयम् अस्ति विधुः, चतुर्थं च अस्ति श्रीवत्स लाञ्छनः। एतानि चत्वारि नामानि अस्मिन् पद्यार्धे सन्ति। आम्, तर्हि अधुना वयं विश्वम्भरः इत्येतस्य शब्दस्य व्युत्पत्तिविचारं कुर्मः। तत्र व्याख्याता कथयति विश्वं बिभर्ति। मन्ये भवद्भिः एतत् PDF फैल् दृश्यमानं स्यात्। विश्वं बिभर्ति इति तत्र संज्ञायां भृतृवृजिदारिसहितविदमः इति एकं सूत्रं भवति। तेन सूत्रेण खच् प्रत्ययः भवति। तर्हि विग्रहः कः? विग्रहः उक्तः विश्वं बिभर्ति। भृञधातुः भरणार्थकः, नाम पोषणार्थकः। विश्वस्य भरणं पोषणं करोति यः सः विश्वम्भरः विष्णुः भवति इति अत्र अभिप्रायः ज्ञेयः। अतः तत्र विश्व इति कर्म उपपदे सति भृ धातोः संज्ञायां भृतृवृजितारिसहितपिदमः इत्यनेन सूत्रेण खच प्रत्ययः भवति। खचः चकारः यः अस्ति अस्य इतसंज्ञा भवति, खकारस्यापि इतसंज्ञा भवति, अ इत्येव अवशिष्यते। अतः विश्व अं भृ अ, अर्थात् खच् सुपो धातु प्रातिपदिके इत्यनेन अम् इत्यस्य लोपः भवति। विश्व भृ अ धातोः सार्वधातुकारधातुकयोः इत्यनेन गुणः भवति, स च गुणः
उरण्डपरः इत्यनेन रपरः सन् प्रवर्तते, अतः विश्व अम् भर अ नैव अम् तु अम् इत्यस्य तु लोपः कृतः खलु। आम्, विश्वभरा इति जायते। विश्वभर इति स्थिते अग्रे सूत्रं प्रदर्शयति, सूत्रांशं किञ्चित् प्रदर्शयति। अरुर्द्विषदजन्तस्य मुम् इति समग्रं सूत्रं भवति। अनेन सूत्रेण मुमागमः भवति। अर्थात् विश्व इत्यत्र यः वकारात् परतः अकारः अस्ति, तस्य स्थाने वकारात् परतः यः अकारः अस्ति, तस्य मुमागमः भवति। मुमः मु अवशिष्यते। अतः विश्व म भर। पुनः अस्य मोनुस्वारः इत्यनेन अनुस्वारः भवति। विश्वं भर, विश्वम्भरः इति रूपं सिद्धं भवति। अहं चिन्तयामि तत्र पाठः अनुस्वारत्वेन दृश्यमानः अस्ति इति। आम्, अनुस्वारत्वेन दृश्यमानः वर्तते। विश्वम्भरः एवम् अत्र रूपं सिद्धं भवति इति विशेषः। सम्यक्। तर्हि अग्रिमम् अधुना पश्यामः वयम्। कैटभजित्। अपि च अत्र महोदय, आम्, अत्र विश्वम्भरः इत्यत्र मुम् आगम इत्युक्ते अन्तिम अचां पूर्वः आम्, भवति खलु? आम्, मिदुचोन्त्यात् परः। हा, अत्र शकारात् परम् आगतं वा वकारात् परम् आगतं वा? नैव नैव नैव। मिदुचोन्त्यात् परः इत्यस्य सूत्रस्य अर्थः अचां मध्ये यः अन्त्यः, तस्मात् परः तस्यैव अवयवः आगत्य मुम् इति तिष्ठति। आ, अतः व अरु अ इति अस्ति। अरुर्द्विषदजन्तस्य, अरुः द्विषत् अजन्तस्य, अजन्तशब्दः भवति विश्व। तर्हि खिदन्ते शब्दे परतः भर इति शब्दः खिदन्तः अस्ति। कथं खिदन्तः अस्ति? यतः अस्य अन्ते यः प्रत्ययः अस्माभिः कृतः सः खित् अस्ति। कः सः? खच्, यः अधुनैव अस्माभिः पठितः। अतः खिदन्ते शब्दे परतः अकारान्तस्य शब्दस्य मुमागमः भवति इति अर्थः अस्ति। अरुर्द्विषदजन्तस्य मुम्। एवं तर्हि सः मुमागमः कस्य भवेत् इति अस्यां स्थितौ मिदचोन्त्यात् परः इति परिभाषा अत्र नियमं करोति। यत् यस्य मुमुक्तः तस्य यावन्तः अचः वर्तन्ते, तेषु अन्तिमः यः अच्, तस्मात् परतः तस्य एव अवयवः च सन् तिष्ठति मुम्। मित्, यः कोऽपि मित्, सः नुम् भवतु मुम् भवतु, यः कोऽपि। अतः अत्र विश्व इत्यत्र वकारोत्तरवर्ती यः अकारः, तस्मात् परतः आगत्य मुम् तिष्ठति। मुमः मु इति अवशिष्यते व्यञ्जनम्। अतस्तस्य अनुस्वारः भवति विश्वम्भरः इति जायते। स्पष्टम्? हा, धन्यवादः। अपि च यद्यपि विश्वशब्दविषये अग्रे अस्माभिः पठिष्यते, तथापि अत्र तदेव विषप्रवेशने इति यः धातुः, तस्मात् धातोः औणादिकः क्विन् क्वन् इति प्रत्ययः भवति। क्वन्, क्वन् प्रत्यये सति एषः शब्दः सिद्धः भवति। क्वनः व इति अवशिष्यते। ततः क्वनः कित् कारणात्, नाम क्वन् इति प्रत्ययः यः अस्ति तस्य कित् भवति इति कारणतः विश् इति धातोः यः तत्र उपधाभूतः ह्रस्वः इकारः भवति, तस्य गुणः न भवति। विश्वदेवाः इत्यत्रापि चर्चा कृता आसीत्। अस्तु, क्वन् विधायकं सूत्रम् उणादिषु द्रष्टव्यम्। अग्रिमं नाम भवति कैटभजित् इति। तद्विषये किं कथयति पश्यामः। अत्र पश्यन्तु। कैटभम् अजैषीत्, कैटभम् अजैषीत्, अत्र पश्यन्तु।
अजयीषीत् कोऽर्थः नाम जितवान्। जि जये, हा? जि इति धातुः श्रूयते खलु, तस्य लुङ्लकारस्य प्रथमपुरुषस्य एकवचने अजयीषीत्, हा? अजयत् इत्यर्थः। इति लुङ्लकारः सामान्यभूतकालार्थे प्रयुज्यते। यः यः कोऽपि भूतकालः भवतु नाम प्रत्यक्षो वा परोक्षो वा सर्वस्यापि अर्थे लुङः प्रयोगः भवति। अतः तत्र नाम कैटभम् अजैषीत् इति विग्रहः उक्तः खलु। कैटभः इति उपपदे सति जी धातोः तत्र कथयति पश्यन्तु। सत्सु द्विष समग्रं सूत्रं। सत्सु द्विष द्रुह दुह युज विद भिदच्छिददिनी राजामुपसर्गेऽपि क्विप्, अनेन सूत्रेण क्विप् इति प्रत्ययः भवति इति। तर्हि कैटभ जि क्विप् इति स्थिते तत्र क्विपः सर्वलोपः भवति, किमपि तस्य नावशिष्यते। अतः तत्र कैटभ जि इति स्थिते तत्र तुगागमः भवति। ह्रस्वस्य पिति कृति तुक् इत्यनेन तुक् भवति। कैटभ जि तुक् कित् अस्ति, अतः कित्वात् आद्यन्तोटकितु इत्यनेन अन्तावयवः भवति। कैटभ जि त कैटभ जित् इति सिद्धं भवति रूपं। कैटभ जित् कैटभ जितौ कैटभ जितः एवं रूपाणि भवन्ति। कैटभः इति कश्चन दैत्यविशेषः, दुष्टराक्षसः। तं जितवान्, तस्य उपरि विजयं प्राप्तवान् इति एतादृशः विष्णुः कैटभजित् भवति इति भावः। अग्रे पश्यामः चेत् विधुः इति नाम अस्ति। विधुः इत्यस्य विषये कथयति पश्यन्तु। विध्यति असुरान् इति, नाम असुराणां वेधं वेधनं करोति, नाम मारणं। विध धातुः अत्र भवति। तस्मात् धातोः शन् विकरणः एषः धातुः भवति। विध इति धातोः पश्यन्तु सूत्रं समग्रं ददाति। पृभिदि पृभृदिव्यधिगृधिदृषिभ्यः, अनेन सूत्रेण कुप्रत्ययः भवति। अत्र पश्यन्तु। पृभृ दिव अधि गृधि दिव व्यधि, हा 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 हा। विध धातु नास्ति, क्षन्तव्यः। अत्र तु व्यध धातुः अस्ति। पश्यन्तु। पृ भी भित्, न न, कथं विग्रहः स्यात्। भिदि, हा भिदि इति इकानिर्देशः कृतः अस्ति। पृपालनपूर्णयोः भिदृ विदारणे, है न, व्यध इति च धातुः अस्ति। इकानिर्देशः कृतः अस्ति व्यध धातोः अपि। अतः अत्र किं कथयति, हा इति कुप्रत्ययः भवति। व्यध इति धातोः कुप्रत्ययः भवति, तदा विद्यति इति सिद्ध्यति, एवं खलु इत्येव चिन्तयामि। का व्यवस्था अस्ति, किञ्चित् एतं धातुं परिशीलयामः। व्यध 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 इत्येव स्यात् खलु। पश्यामः। व्यध न, अस्ति अस्ति, व्यधताडने, एवम् एवं, सम्यक्। तर्हि अत्र पश्यन्तु। विद्यति कथं सिद्ध्यति, व्यध इति अस्ति खलु, हा सम्प्रसारणं भवति। ग्रहीज्या वै विरचितनाम् इति च, ग्रहीज्या वै व्यधि एतत् पश्यन्तु अस्ति खलु, व्यधि। हम्म। तर्हि अत्रापि सम्प्रसारणं भविष्यति। व्यधधातोः कुप्रत्ययः कृतः खलु, तत्र कुत्र, विधुः इत्यत्र। हम्म। विधुः इत्यस्य चन्द्रः इत्यपि अर्थः भवति खलु। अतः व्यध् इति धातोः कुप्रत्ययस्य उ इति अवशिष्टः। किति ङिति च भवति, किति एतस्य अनुवर्तनं भवति। किं भवति, सम्प्रसारणं भवति। अतः व्यध् कु इति स्थिते सम्प्रसारणं भवति।
सम्प्रसारणं नाम वकारस्य इकारः यणः इक् इति सम्प्रसारणं भवति खलु इग्गणः सम्प्रसारणम् इत्यनेन। अतः एवमेव स्थितिः आगच्छति तत्रापि पश्यन्तु। व इ अध कु हा? तदनन्तरं सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति, अर्थात् इकार अकारयोः स्थाने इकारः एव भवति। अतः विद् इति लभ्यते। वस्तुतः मूलतः धातुः व्यध् इति भवति। सम्यक्। अतः विद् कु विधु कु एतस्य उ अवशिष्यते विधु। लघुपदगुणः तु न भवति, अतः कु इति कित् अस्ति। अतः समीचीनम्। पुनः तत्रैव गच्छामः, पश्यामः। हा, पृ भिदि व्यधि गृधि दृषिभ्यः कुप्रत्ययः भवति। सम्यक्। एतदपि सिद्धम्। इदानीं विधुः, एतदनन्तरं विधुः इत्यपि विष्णोः नाम। तदनन्तरं श्रीवत्सलाञ्छनः इति अस्ति। सम्यक्। तर्हि तत्र श्रीवत्सलाञ्छनः कः अर्थः, कथं विष्णोः एतद् नाम सम्भवति पश्यामः। किं कथयति व्याख्याता, कं विशेषं कथयति पश्यन्तु। अत्र पश्य, आदौ वत्स शब्दस्य व्युत्पत्तिं कथयति। वदति महत्त्वं नाम यः महत्त्वं वदति अथवा यत्किमपि महत्त्वं वदति। यः महत्त्वं वदति, यत् महत्त्वं वदति, या महत्त्वं वदति, एवं कथञ्चिदपि विग्रहः भवितुमर्हति। अत्र सामान्यतया उक्तं वदति महत्त्वं, तत्र यः इति अस्माभिः अध्याहारेण स्वीकर्तव्यं पदं। नाम यः महत्त्वं वदति सः वत्सः भवति। समीचीनं। पश्यन्तु कथं। वृतृ वदि वचि वसि हनि कमि कषिभ्यः सः। सम्यक्। अत्र वद् इति धातुः अस्ति खलु, एषः धातुः। अस्मात् धातोः सप् प्रत्ययः भवति। इक् प्रत्ययेन निर्देशः कृतः अस्ति। वस्तुतः मूलतः तु एषः धातुः दकारान्तः एव भवति। अतः वद् स इति स्थिते तत्र वद् इत्यत्र यः दकारः अस्ति तस्य खरिच इत्यनेन चर्त्वं भवति, तकारः आगच्छति। वत् स वत्सः इति प्रयोगः सिद्धः भवति। तर्हि महत्त्वं यद्वदति सः वत्सः भवति। वस्तुतः महत्त्वं तु अत्र प्रसङ्गानुरोधेन आनीयते अर्थः। यत्किमपि वदति अथवा यः कोऽपि वदति सः वत्सः भवितुम् अर्हति। हा? वाङ्मये कस्मिंश्चित् विशिष्टे अर्थे अपि एषः शब्दः रूढः भवति। यतः वत्सः नाम पुत्रः, हा? गोशावकः इत्यादिषु अर्थेषु अपि वत्सशब्दः प्रयुज्यते। परन्तु यः वदति सः वत्सः एवं व्युत्पत्तिः अत्र, यतः मूलतः वद इति धातुः अस्ति खलु, अतः। समीचीनं। तर्हि वत्सशब्दः आदौ साधितः। अधुना श्रीवत्सशब्दं साधयति। किं कथयति। श्रीयुक्तः वत्सः, श्रीवत्सः उत्तरपदलोपी समासः अस्ति अत्र। अस्ति खलु तत् शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति वार्तिकम् अस्ति। यथा शाकप्रियः पार्थिवः, शाकपार्थिवः तद्वद् इदमपि। अतः श्रीयुक्तः वत्सः श्रीवत्सः, तत्र युक्त इति यत् उत्तरपदम् अस्ति नाम पूर्वपदे अपि यत् उत्तरपदं भवति तस्य लोपः भवति, समासः च भवति, तत्पुरुषः समासः भवति श्रीवत्सः। श्रीशब्दः अपि श्री इति धातोः क्विप् वचि प्रच्छि इति उणादिसूत्रद्वारा क्विप् प्रत्ययं धातोः दीर्घं च कृत्वा सिद्ध्यति। श्रीशब्दः लक्ष्म्यर्थः। हा, तर्हि श्रीयुक्तः वत्सः यः भवति सः श्रीवत्सः भवति। सम्यक्। तर्हि पश्यन्तु, श्रीवत्सः महत्त्वलक्षणं, श्रीयुक्तः वत्सः श्रीवत्सः महत्त्वलक्षणं नाम वत्सः इत्यस्य कः अर्थः दृष्टः। महत्त्वं वदति इति सः वत्सः, सः यः कोऽपि भवितुमर्हति। श्रिया युक्तः वत्सः श्रीवत्सः, नाम लक्ष्म्या युक्तः वत्सः श्रीवत्सः। तर्हि वत्सः अधुना कीदृशः जातः।
लक्ष्म्या युक्तः जातः। वत्सः नाम यः वदति सः अधुना लक्ष्म्या युक्तः जातः। हम्म? तर्हि पश्यन्तु, श्रीवत्सः लाञ्छनं यस्य। पश्यन्तु, एतत् मध्ये यदस्ति एतत् पश्चात् वदामि, श्वेतरोमावर्तविशेषः एतत् पश्चात् वदामि। लाञ्छनमिति पश्यन्तु, श्रीवत्सः लाञ्छनं यस्य। लाञ्छनम् इत्यस्य अर्थः भवति चिह्नं। हम्म? लाछि इति धातुरेव भवति, तस्य नुमागमः क्रियते चेत् लाञ्छ इति धातुः जायते। लाञ्छ धातोः ल्युट् प्रत्ययः भवति, तस्य अनादेशः भवति। भावे ल्युट् च इत्यनेन। अथ लाञ्छ लाञ्छन, लाञ्छनशब्दस्य अर्थः चिह्नम् अथवा नाम, आख्या, अभिधानम् इत्यपि भवति। हा, तर्हि कथं विग्रह श्रीवत्सः लाञ्छनं यस्य, नाम श्रीवत्सः चिह्नं यस्य, नाम यस्य चिह्नं तादृशम् अस्ति यत् महत्त्वं वदति। कस्य? तस्य, यस्मिन् तत् अस्ति लाञ्छनम्, अर्थात् चिह्नम् अस्ति, तच्च श्रीयुक्तम् अस्ति। अथ श्रीवत्सत्वं तस्य लाञ्छनस्य अस्ति। अतः तादृश श्रीयुक्तः वत्सः, श्रीवत्सः लाञ्छनं भवति यस्य, सः श्रीवत्सलाञ्छनः भवति। हम्म? तर्हि महत्त्वलक्षणं नाम तत्र कथं, नाम एतत् लाञ्छनं यद् वर्तते तद् महत्त्वं प्रतिपादयति, महत्त्वं वदति अस्य विष्णोः, तत् कीदृशं चिह्नं, तत् कीदृशम् अस्ति इति चेत् श्वेतरोमावर्तविशेषः। हम्म? अत्र कश्चन अन्यः एकम् इतोपि स्पष्टीकरोति, पश्यन्तु, पादटिप्पण्यां पश्यतु। क्रुद्धस्य दुर्वाससः, दुर्वासः आसीत्, सः क्रुद्धः जातः, पौराणिककथा काचित् स्यात्, पदाघातरूपः। तदा सः पादेन आघातं कृतवान् विष्णोः उपरि। किमपि प्रकरणं स्यात्, अहं न जानामि तां पौराणिकीं कथां, भवत्सु कोऽपि जानाति चेत् पश्चात् वक्तुं शक्नोति। कश्चन दुर्वासः क्रुद्धः सन् विष्णोः उपरि पादेन आघातं कृतवान्, तदा तत्र एकः रेखाविशेषः जातः। हम्म? रेखाविशेषः नाम चिह्नविशेषः, नाम लाञ्छनं जातं। रेखाविशेषः श्रीवत्सः, नाम सः रेखाविशेषः अत्र श्रीवत्सः इति शब्देन विवक्ष्यते। तदेव अत्र प्रकारान्तरेण किं वदति, श्वेतरोमावर्तविशेषः, नाम कश्चन आवर्तविशेषः वर्तते, नाम रेखाविशेषः वर्तते तस्य विष्णोः रोमसु, नाम विष्णोः शरीरे विद्यमानः चिह्नविशेषः वर्तते एकः, यस्य नाम वर्तते श्रीवत्सः। नाम तर्हि अन्ततः का स्पष्टता प्राप्ता, विष्णोः शरीरे एकं चिह्नम् अस्ति, एकः चिह्नविशेषः अस्ति, यस्य नाम वर्तते श्रीवत्सः। तादृशः विष्णोः शरीरे विद्यमानस्य तादृशस्य चिह्नस्य यस्य नाम वर्तते श्रीयुक्तः इति। तादृशं श्रीयुक्तः इत्याख्यं लाञ्छनम् अर्थात् चिह्नं वर्तते यस्य, बहुव्रीहि अस्ति, हा? सः श्रीवत्सलाञ्छनः विष्णुः अस्ति इति अभिप्रायः। समीचीनम्। लाञ्छनमिति कलङ्कः इति न कलङ्क वा? नाम न न न तत्र साक्षात् कलङ्कार्थोऽपि भवति, परन्तु साक्षात् कलङ्कार्थः नास्ति। इदानीं पश्यन्तु, कलङ्कमपि चिह्नमेव, परन्तु तत्र दुष्टार्थः भवति। हा, यथा दुष्टार्थः भवति। यथा अत्र यथा समीचीनार्थे अस्ति। यथा न न, वस्तुतः लाञ्छनशब्दस्य दुष्टार्थः नास्ति एव, परन्तु तद् एवं। अन्यासु भाषासु पृष्टं, हिन्द्यामपि अस्ति हिंदी एव अहं कि इसने मुझे लाञ्छनो। ये लांछन लगाया, ये किया, वो किया, है ना। तथा परन्तु लाञ्छन शब्दस्य वस्तु चिह्नार्थः एव भवति। वस्तुतः तत्रापि तादृश एव अर्थः। इदानीं यथा कश्चन दुष्टं कर्म करोति, तदा पूरा तस्य कृते कश्चन दंडविशेषः दीयते स्म कि चलो गधे पर बिठा करके उसे जूतों की माला पहनाओ और उसे पूरे नगर में घुमाओ। तदा तेन वो जूतों की माला जो है कंठे एव धारणीया भवति स्म, दण्डः दीयते स्म। त्वया बहिः आगन्तव्यं चेत् तर्हि जूतों की माला धृत्वा एव बहिः आगन्तव्यम्।
हा? तदा तं दृष्ट्वा एव नाम तस्य कर्मत्वस्य चिह्नं भवति स्म, लाञ्छनं भवति स्म। ओह, देखो इसके ऊपर लांछन लगा है। लांछन का तात्पर्य दुष्टता का चिन्ह इसके ऊपर लगा है। जिस दुष्टता के चिन्ह के अनुसार जो है अब यह पहचाना जाता है कि इसने दुष्ट कार्य किया है। अतः ततः आरभ्य एव यदा नाम कस्यचित् कृते दुष्ट इदानीम् एतद् अद्यत्वेपि अस्ति। उदाहरणाय कश्चन कारागारे स्थाप्यते, हा? तर्हि तस्य कृते एकं पृथक्तया कैदियों वाली ड्रेस होती है एक, तत् कारागारे कारागारे ये स्थाप्यन्ते तेभ्यः एकं पृथक् परिधानं भवति। ते तत् परिधानं दृष्ट्वा यदा लोके कदाचित् आगच्छन्ति अथवा इतस्ततः नीयन्ते पद्भ्यां वा यानेन वा, दूरादेव ज्ञायते, ओह ये कैदी है, ये अपराधी है, ये दुष्ट है, ये दुष्टात्मा है। किमर्थं? यत् तस्य शरीरे तादृशं लाञ्छनम् अस्ति। लाञ्छनं नाम तादृशं चिह्नम् अस्ति। तच्च चिह्नं, तच्च लाञ्छनं साक्षादपि भवितुमर्हति, अपि च शब्दैरपि भवितुमर्हति। यथा कश्चन लोके कुख्यातः जायते, परन्तु तस्य शरीरे चिह्नविशेषः न दृश्यते। नाम सः एवम् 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 एवं यथा तथा करोति, एवं करोति। यथा उदाहरणाय अद्यत्वे अत्र उत्तरभारते विशेषेण हिमाचलपञ्जाबराज्ययोः मध्ये बहु कोलाहलः जायमानः अस्ति, युद्धस्थितिः अस्ति, तथा अस्ति। तर्हि ते पञ्जाबतः ये अत्र आगच्छन्ति, ते द्रष्टुं सामान्य सिक्ख जनाः इव भवन्ति, परन्तु तेषु अन्तः कश्चन दुष्टः गुणः अस्ति। ते पृथक्तया पञ्जाबराज्यम् अस्माकं पृथक् भवतु इति। अतः ते यद्यपि तथा न प्रकटयन्ति, परन्तु यद्यपि उत्तमाः अपि सन्ति सिक्खजनाः, दुष्टाः अपि सन्ति, परन्तु यदा ते किञ्चित् तेषाम् आगमनेन नाम अद्यत्वे वाचिकं लाञ्छनं सर्वत्र जायमानमस्ति। नाम ये खालिस्तान वाले हैं, ये दुष्ट हैं, ये ऐसा वैसा कर रहे हैं, है ना? अतः शाब्दिकं लाञ्छनम् अपि भवति, परन्तु शाब्दिकं लाञ्छनमपि तदा एव सम्भवति यदा तस्य पृष्ठे किमपि कारणं भवति, भूतं स्थूलं लाञ्छनमपि यदा भवति। तर्हि स्थूलं लाञ्छनं तेषां किम् अस्ति? ते वो जो था एक क्या, 80 के दंगों से अगर आप इतिहास से वाकिफ हो, कौन था वो? जर्नैल सिंह, संत जर्नैल, संत सुंत तो नहीं था, वो आतंकवादी था, जर्नैल सिंह भिडरावाला हैं? तो तस्य पोस्टर् संस्थाप्य एषः अस्माकम् आदर्शपुरुषः अस्ति, यः पञ्जाब मध्ये लक्षशः हिन्दूनां कर्तनं कृतवान्, निरपराध हिन्दूनां। तादृशं ते महापुरुषं मन्वानाः सन्ति। अतः इदानीम् अस्माकं पक्षात् तेषां कृते एकं लाञ्छनम् अस्ति कि भैया ये दुष्ट लोग हैं। तर्हि तैः तादृशानि चिह्नानि यदा प्रकट्यन्ते, तदा एवं रीत्या लाञ्छनशब्दः तत्र अन्यासु भाषासु नाम दुष्टार्थे रूढः जातः वर्तते इति दृश्यते। वस्तुतः तथा नास्ति। संस्कृतवाङ्मये तु लाञ्छनशब्दः नाम चिह्नार्थे भवति। एवम् अत्र विशेषः अस्ति। एते तत्र विष्णोः इमानि ऊनचत्वारिंशत् नामानि अद्य सम्पन्नानि। इदम् महोदय, आम् आम् तत्र वदति महत्त्वं वत्सः इति वदधातुः तत्र मूलधातुः। आम् आम् तु पुत्रार्थे यः वत्सः इति अस्ति, तस्य मूलं किम्? एतदेव अस्ति वा? शक्यते। सोऽपि किमपि किमपि वदति खलु, अम्ब अम्ब मा मा, अथवा जन्मसमये एव टैं टैं करके रोना शुरू करता है इति किमपि, हा? हम्म, अतः यः कोऽपि अस्तु वत्सः अस्तु। वा भवतु, सः किमपि किमपि हम्म, वदत्येव, हा? अतः व्युत्पत्ति नाम प्रकृतिप्रत्ययविभागदृष्ट्या अर्थान्वेषणं करणीयं। तर्हि किन्तु तत्र महत्त्वम् इति कथं वदति महत्त्वम् न इति? न न न न। महत्त्वं तु अत्र तदेव मया उक्तं खलु पूर्वं। महत्त्वम् इति तु अत्र प्रसङ्गानुरोधेन आनीतमस्ति। यतोहि, ओ, वदति इत्येव। हा, यतोहि तस्य शरीरे, विष्णोः शरीरे तादृशं चिह्नम् अस्ति, यत् तत् चिह्नं तस्य विष्णोः महत्त्वं वदति। इदानीं महत्त्वं कीदृशं तदर्थं तु तस्य कथा ज्ञातव्या। आमाम्। दुर्वाससः सकाशात् सः किमर्थं पादताडनं भुक्तवान्, स्वीकृतवान्, एतत् सर्वं तस्य पौराणिकलीलासु अंततः महत्वमेव भवति। अब जैसे श्री कृष्ण है, उसको रणछोड़ भी कहते हैं कि भैया आम्। रणक्षेत्रं यथा चोराः अथवा भीरवः यथा रणं स्वीकृत्य धावन्ति, तथा धावति सः, हा?
नाम ये तो वीर पुरुषों के लक्षण नहीं भैया, ये तो कायरों के मक्कारों के लक्षण है। परंतु स बहु चतुरः, सः जानाति धर्मः कथं रक्षणीयः। धर्मस्य रक्षणार्थं क्वचित् कस्यचित् वञ्चना कर्तुम् आपतति चेदपि करणीया सा धर्मस्य रक्षा मुख्या अस्ति। अतः अन्ततः तस्य रणछोड इति नाम अस्ति चेत् तत्रापि तस्य महत्त्वमेव अस्ति, अरे श्रीकृष्ण रणछोड थे। अतः एतादृशः प्रसङ्गः तस्यापि कश्चन स्यात्। दुर्वाससः सकाशात् सः पादप्रहारं भुक्त्वा तत् चिह्नं स्वशरीरे उत्पादितवान्, कापि कथा स्यात्, अहं तां कथां विस्तरेण न जानामि। परन्तु आम्, हम्म। एतादृशं चिह्नं तस्मिन् अस्ति, तेन तस्य महत्त्वस्य ज्ञानं भवति, अतः अत्र वदति महत्त्वम् इत्युक्तम्। इदानीं यदा पुत्रार्थे अस्ति तर्हि अम्ब अम्ब अथवा भोजनं देहि इति यः वदति सः अपि वत्सः भवितुम् अर्हति खलु। तत्प्रसङ्गानुरोधेन तत्र अवगन्तम्। अस्तु महोदय, अवगतम्। भवती भूषणसारकक्षायामपि अस्ति खलु उदिता महोदय? आमाम्। अस्तु अस्तु, धन्यवादः। हा, ततः अग्रे पश्यन्तु। हम्म, उत्तमः प्रश्नः, समीचीनं। हा, तर्हि एतावता ऊनचत्वारिंशत् नामानि अत्र विष्णोः सम्पन्नानि भवन्ति। इदानीम् अग्रे, हा, तत्र नामद्वयं श्रीकृष्णस्य पितुः अस्ति। अत्र पश्यन्तु किं कथयति, द्वे कृष्णपितुः अन्ते लिखति, नाम एवं रीत्या यथा अत्र अन्ते लिखितवान् खलु, ऊनचत्वारिंशत् विष्णोः, नाम विष्णोः ऊनचत्वारिंशत् इमानि नामानि। एवम् अत्र द्वे कृष्णपितुः, नाम कृष्णस्य पिता यः तस्य द्वे नामनि स्तः इति। आ, पद्यं तु भवतां पुरतः अस्ति एव, नाम तदेव द्वाविंशस्य अग्रिमपादद्वयमस्ति। वसुदेवोऽस्य जनकः स एवानकदुन्दुभिः इति। अस्य अस्यां पङ्क्तौ तत्र पदद्वयम् एव अस्ति। तर्हि पश्यन्तु, वसुदेवः जनकः, नाम अस्य जनकः, अन्वयः कथम्, अस्य जनकः, अस्य नाम कस्य, यस्य चर्चा चलति। इतः पूर्वं कस्य चर्चा जाता अस्ति, विष्णोः चर्चा जाता अस्ति। समीचीनम्। अपि च वस्तुतः अधुना अ, पश्यन्तु, अवतारवादः एकः वर्तते, विशुद्धः वैदिकवादः एकः वर्तते। वैदिकवादे विष्णुः नाम सर्वव्यापकः परमात्मा परमेश्वरः। अवतारवादे तस्य ईश्वरस्य एव अवताराः जाताः इति, परन्तु तत् सर्वैः नाङ्गीक्रियते। अवतारवादः सर्वैः नाङ्गीक्रियते, नाम ईश्वरः निराकारः सर्वव्यापकः वर्तते, एकः सर्वेषु आकारेषु निराकारः सन् सः ईश्वरः तिष्ठति इति वैदिकी अवधारणा। पौराणिकास्तु तावत् नैव सः ईश्वरः अवतारं गृह्णाति, अवतारं गृहीत्वा शरीररूपं धृत्वा अत्र प्रकटितो भवति इति च। अतः विष्णोः यानि ऊनचत्वारिंशत् नामानि अस्माभिः इतः पूर्वं दृष्टानि, यद्यपि तत्र वैदिकरीत्यापि अर्थः सम्भवति, सर्वव्यापकः यः विष्णुः अस्ति। अपि च विष्णुः कृष्णस्य नामान्तरं यद् वर्तते, अवतारी पुरुषः यः इत्युच्यते, तस्यापि समन्वयं भवति। इदानीं यस्य पितृद्वयस्य चर्चा अधुना क्रियमाणा अस्ति, अ, सः तु अस्ति श्रीकृष्णः एव। सर्वव्यापकः परमात्मा, तत्रापि अवतारपक्षे समन्वयः, सर्वव्यापकः परमात्मा यः अस्ति तस्य तु कोऽपि जनकः भवितुमेव नार्हति, सः तु आदिरहितः अन्तरहितश्च वर्तते। समीचीनम्। सा स्वकीया स्वकीया श्रद्धा, स्वकीया स्वकीया च अवधारणा अस्ति, यत् अस्माभिः अवतारवादः ग्राह्यः अथवा न ग्राह्यः इति। अस्तु, वसुदेवः इति एकं नाम अस्ति, नाम नाम अस्य जनकः, नाम विष्णोः जनकः सः अस्ति। सः कः, वसुदेवः। अपि च सः कः, आनकदुन्दुभिः इति। हम्म? तर्हि नामद्वयमेव अत्र अस्ति, तत्रापि वसुदेव इति शब्दस्य विषये पश्यन्तु, वसुषु दीव्यति। हम्म? इदानीं तत्र पूर्वम् अपि वसुशब्दः अस्माकम् आगतः आसीत्, अपि च वसुशब्दः बहवर्थकः भवति। तत्र
वृक्षविशेषोऽपि भवति अपि च तत्र अष्टवसवः इति ख्याताः वर्तन्ते खलु तस्मिन् अर्थे अपि वसुशब्दः भवति अपि च दीप्तिः इत्यपि अर्थः भवति अपि च पृथ्वी रत्नम् इत्यपि अर्थः भवति धनम् इत्यपि अर्थः भवति बहवः अर्थाः भवन्ति अतः वसुषु दीव्यति दीव धातु तु दिवु क्रीडा विजिगीषा मोदमद स्वप्न कान्ति गति इति बहवः अर्थाः सन्ति अस्य धातोः अतः वसु इति उपपदे सति दिवधातोः पचाद्यच् अर्थात् नन्दिग्रही पचादिभ्यो ल्युणिन्यच इत्यनेन सूत्रेण अच् प्रत्ययः भवति तर्हि वसु दिव अच् अचः अवशिष्यते पुगन्तलघुपदस्य चैतन्येन सूत्रेण हाँ दिव इत्यत्र विद्यमानस्य इकारस्य एकारः भवति वसुदेव अ वसुदेव ततः विभक्तिकार्ये कृते वसुदेवः इति रूपं सिद्धं भवति जनि प्रादुर्भावे इति धातोः णुल् प्रत्ययं कृत्वा जनकः इति रूपं सिद्धं भवति णुल् वा अथवा अन्यः वा यद्यपि जनकशब्दः अत्र न प्रयुक्तः वर्तते जनकः तु सामान्यतया उक्तः वर्तते नाम तस्य पिता आम् णुल् प्रत्ययकृते सति सिद्ध्यति णुल् त्रिचौ इति अस्तु वसुदेवः इति सिद्धं खलु अपि च वसु शब्दस्य अपि प्रकृतिप्रत्ययः पूर्वम् अस्माभिः चर्चितः आसीत् वा आम् वसधातोः औणादि औणादिकः औणादिः उप्रत्ययः भवति श्रुस्वृस्नि हीति इति किमपि दीर्घं सूत्रमस्ति तेन भवति प्रत्ययः अस्तु अपरं नाम पश्यन्तु वसुदेवस्य आनकदुन्दुभिः बहु विचित्रं नाम अनुभूयते खलु परन्तु तस्य नाम विशेषणपरतया नामानि कानिचन भवन्ति खलु तादृशं नाम वर्तते इदं कथं पश्यन्तु आनकैः आनकं नाम भेरी भेरिः वाद्यविशेषः भवति दुन्दुभिः दुन्दुभिः नाम एषः अपि वाद्यविशेषः भवति नगाडा इति वदामः हिन्दीभाषायां ढोल् नगारे आनकैः अर्थात् दुन्दुभिः च उपलक्षितः नाम आनकैः दुन्दुभिः उपलक्ष्यते नाम सम्बोध्यते नाम यस्य नाम अथवा यस्य अस्तित्वं यस्य जन्म इत्यादिकम् आनकैः अपि च दुन्दुभिः ज्ञायते कथं पश्यन्तु वसुदेव जन्मनि नाम यदा वसुदेवः जन्म प्राप्तवान् देवैः नाम देवलोकादेवैः आनकदुन्दुभीनां वादनं कृतम् नाम देवाः अपि आगत्य ते जानन्ति इदानीं वसुदेवः जन्म प्राप्तवान् अस्य अग्रे कृष्णः भविष्यति सः दुष्टसंहारकः भविष्यति अतः तादृशः सः वसुदेवः यस्य जन्मसमये देवाः आगत्य तत्र नाम आनकैः आनकानां दुन्दुभीनां च तत्र वादनं कृतवन्तः इति अत एव अत्र वस्तुतः बहुव्रीहिः स्वीक्रियते आनकाः दुन्दुभयः सन्ति यस्य जन्मनि तादृशः एषः आनकदुन्दुभिः वर्तते वसुदेवः अतः एवं रीत्या अस्य अत्र नामकरणं श्रूयते वाङ्मये तद् अमरकोशकारेण अत्र लिखितम् आङ् उपसर्गपूर्वक प्राणने इति धातोः णुल् प्रत्ययं कृत्वा आनक इति शब्दः सिद्धः भवति योरनाको इत्यनेन सूत्रेण तस्य एषः आदेशः भवति दुन्दुवि दुन्दु इति अव्यक्तं शब्दं भवति यदा तस्य वादनं कुर्मः तर्हि दुन् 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 इति जायते खलु अतः दुन् दुन् इति अव्यक्तशब्दः अव्यक्तशब्देन भाति नाम स्वकीयं शब्दं सर्वत्र प्रसारयति तादृश बृहद् धक्का रूपं हिंदी में उसको नगाड़ा बोलते हैं तादृशं भवति तादृशः भवति दुन्दुभि शब्द पुल्लिङ्ग तादृशः दुन्दुभिः भवति अतः दुन्दु उपपदे भा धातोः कि प्रत्ययः भवति औणादिकः कि प्रत्ययः बाहुलकात् भवति नाम विशेषण सूत्रं तदर्थं नास्ति बहुल उणादयो बहुलमित्यत्र बहुलग्रहणसामर्थ्यादेव सः कि प्रत्ययः भवति तर्हि दुन्दु भा कि
आतौ लोपे इति चैत्यनेन भा इत्यस्य आकारस्य लोपः भवति कि एतस्य इ अवशिष्यते दुन्दुभ इ दुन्दुभि मेलनेन दुन्दुभिः इति रूपं सिद्धं भवति इति श्रीकृष्णस्य पितुः नामद्वयम् अत्र चर्चितम् अभूत्। अग्रिमे पाठे सप्तदश बलभद्रस्य नामानि आरब्धानि भविष्यन्ति। अद्यतनपाठे कोऽपि संशयः अस्ति चेत् पृच्छन्तु, अन्यथा वयं मङ्गलाचरणं कुर्मः। महोदय नमस्ते महोदय। हाँ जी। जनक इति शब्दस्य व्युत्पत्ति अर्थं महोदय यदि नवुल् प्रत्यय तत्र युज्यते तत्र आम्। महोदय केन सूत्रेण तत्र अत् उब्धायाः यः वृद्धिं प्राप्नोति तस्य निषेधः अस्ति महोदय। जनीवध्योश्च इत्यनेन वृद्धिः न भवति। अस्तु महोदय। सम्यक्। हाँ सम्यक् हाँ, महोदय, धन्यवादः। तर्हि अद्य एतावत् पर्याप्तम्। अग्रिमं श्लोकम् अग्रिमे सप्ताहे पश्यामः। महोदय महोदय पुनः अत्र महोदय यः जनि इति धातुः अस्ति, आम्। जनक इति शब्द शब्दस्य व्युत्पत्त्यर्थं आम्। तत्र मध्ये निच् अपि प्रत्ययः अस्ति महोदय। हाँ निचि जन। अर्थे अस्ति महोदय। हाँ हाँ हाँ, जनि वक्तुं योग शक्य, हाँ निच् योग वक्तुं नोन् तत्र महोदय नेर् निटि इति सूत्रेण एकस्य। लोपः भवति, सत्यम्। अत एव व्युत्पत्तिः जनयति इति जनकः इत्युच्यते खलु। जायते इति तु तथा न उच्यते। नाम यः उत्पादयति, जो पैदा करता है, वो जनक है। तद् अस्- णिचः णेर् इत्यनेन लोपः। अत्र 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 महोदय यः निच् अस्ति सः प्रेरणार्थक अस्ति महोदय हाँ, अस्मिन् प्रेरणार्थक एव। सन्दर्भे। प्रेरणार्थक एव, प्रेरणार्थक एव। अस्तु महोदय, अस्तु यतः महोदय, स्वयं धन्यवादः महोदय। जायते इति जनकः न, जनयति इति जनकः, एवं खलु। आम् आम् महोदय, अवगतं महोदय, धन्यवादः। हाँ। अपि च तत्र जनी प्रादुर्भाव इत्युच्यते खलु। हा सत्यं। तत्र क्षणमेकं। कृदन्ते हा वस्तुतः अण्यन्तः प्रयोगः अपि जनकः एव। हरि ओम्। आम् आम्, शृणोमि महोदय। यः जायते सः अपि जनकः, यः जनयति सः अपि जनकः। प्रसङ्गानुरोधेन अर्थः ग्राह्यः। अस्तु महोदय। इत्युक्ते महोदय अन्यन्त इत्युक्ते महोदय स्वार्थे। नैव नैव। तत्र जनी प्रादुर्भावे एषः तु दिवादिगणस्थः धातुः अस्ति। अत्र स्वार्थे णिच् न भवति। तद् तद् महोदय अन्यन्त इति प्रयोगः कथं महोदय। न न न, अरे हर एक धातु का अणिजंत और अणिजंत दोनों टाइप के प्रयोग होते हैं ना। अस्तु अस्तु तो अस्तु अस्तु। खाली जब हम जन धातु से अणुल करेंगे तो अर्थ क्या होगा? जायते इति जनकः। अस्तु महोदय, जायते इति जनकः पुनश्च जनयति इति अपि जनकः। जनयति इत्यपि जनकः। अस्तु महोदय, अवगतम् अवगतम्। परन्तु प्रसङ्गानुरोधेन तत्र अर्थः ग्राह्यः। यत् अणिजर्थो वा अणिजर्थो अवगतं महोदय, इति अस्ति। अवगतम्। तर्हि सम्यक्। यदि अन्यः प्रश्नः न, तर्हि वयं मङ्गलं कर्तुं शक्नुमः इति चिन्तयामि। ॐ विश्वानि देव सवितत्तुरितानि परासुवा यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सर्षिये चामृताय च। एवञ्च तत्र अमरकोशः इत्याख्यस्य ग्रन्थस्य आम् प्रथमकाण्डस्य स्वर्गवर्गस्य एकविंशः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं श्लोकमादाय उपस्थिताः भविष्यामः। तावता नमामः। शुभदिनम्।